सौभाग्य से मिला है आपको ये चमत्कारी मंत्र सुनकर आप भी अपना भाग्य बदलें, क्योंकि यह मंत्र कोई साधारण मंत्र नहीं बल्कि दिव्य चमत्कारी सौभाग्य लक्ष्मी मंत्र है। भक्तों, जिसने भी इसे सच्चे मन से सुना उसकी किस्मत बदल गई। अगर आप लगातार धन की तंगी से जूझ रहे हैं, लक्ष्मी कृपा से आपका घर अभी तक वंचित है, तो आपके लिए ये मंत्र बहुत ही लाभकारी साबित होने वाला है। भक्तों, इस मंत्र को सच्चे मन से सुनने वाले हजारों लोगों ने चमत्कार महसूस किया है। आप भी सच्ची श्रद्धा भाव से श्रवण करें। सौभाग्य लक्ष्मी आज आपके भाग्य को चमकाने जरूर आएंगी। भक्तों, आप धैर्य के साथ सही कर्म करते रहें और कुछ देर समय निकालकर मां लक्ष्मी का ध्यान करते हुए अपने जीवन को धन ऐश्वर्य से परिपूर्ण करने और मनोवांछित फल प्रदान करने की विनती मां लक्ष्मी से करते हुए मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार जरूर सुने। मंत्र पाठ खत्म होते ही माता लक्ष्मी आपकी सभी मनोकामनाओं की पूर्ति करना प्रारंभ कर देंगी। भक्तों, इस चमत्कारी मंत्र पाठ को सच्चे दिल से श्रवण करें, आपका भी भाग्य चमक जाएगा। भक्तों, ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्त धन धान्यः सुतान्वितः मनुष्यो मत प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः। मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वाबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ सर्वा बाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सौभाग्यलक्ष्म्यै नमः। अगर आपको ये मंत्र लाभप्रद लगा हो तो इसे लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी बजाना न भूलें। धैर्य रखें और सही कर्म करते रहें। माता लक्ष्मी आपके भाग्य को चमकाने जरूर आएंगी भक्तों।